ओम नमः शिवाय। आपण श्रवण करत आहात शिवस्तुती। भवाय चंद्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मंगलम। वृषारूढाय भीमाय व्याघ्रचर्मांबराय च पशूनां पतये तुभ्यं गौरीकान्ताय मंगलम। भस्मोद्धूलितदेहाय व्यालयज्ञोपवीतिने रुद्राक्षमालाभूषाय व्योमकेशाय मंगलम। सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मंगलम। मृत्युंजयाय सांबाय सृष्टिस्थित्यन्तकारिणे त्र्यंबकाय सुशान्ताय त्रिलोकेशाय मंगलम। गंगाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुरघ्नाय वामदेवाय मंगलम। सद्योजाताय शर्वाय दिव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पंचवक्त्राय मंगलम। सदाशिवस्वरूपाय नमस्तत्पुरुषाय च अघोराय च घोराय महादेवाय मंगलम। मंगलाष्टकमेतद्वै शम्भोर्य कीर्तयेद्दिने तस्य मृत्युभयं नास्ति रोगपीडाभयं तथा।